जी चलो, शुद्धिकरण मंत्र के साथ शुरुआत करते हैं ललिता सहस्र नामावली का। ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः। ॐ स्वस्ति श्री गणेशाय नमः। श्री सरस्वत्यै नमः। गुरुदेवताभ्यो नमः। इष्टदेवताभ्यो नमः। ॐ जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। संकल्प प्रार्थना। ओम श्री मात्रे नमः। हे जगदम्बे, हे ललिता अंबिका, आज हम सभी भक्तजन आपकी कृपा से शुद्ध हृदय और विनम्र भाव से ललिता सहस्र नाम स्तोत्र पारायण का संकल्प करते हैं। इसके शुभ स्पंदन जल में, भोजन प्रसादी में और हमारे घर के वायुमंडल में समाहित हो। हमारा प्रत्येक कार्य, ग्रह सेवा हो या पारायण, सब आपकी पूजा मानी जाए। हे माँ, आप हमारे मस्तक पर आपका आशीर्वाद का तिलक सदैव रहे। हमारे मन में प्रेम, वाणी में मधुरता, हृदय में साहस और करुणा बनी रहे। यह पारायण हमारे और समस्त विश्व के जगत के कल्याण हेतु सफल हो। ओम तत्सत। ओम श्री मात्रे नमः। अथ श्री ललिता सहस्रनाम स्तोत्रं विनियोगः। अस्य श्री ललिता सहस्रनाम स्तोत्रमाला मन्त्रस्य वशिन्यादिवाग्देवता ऋषयः, अनुष्टुप् छन्दः, श्री ललिता परमेश्वरी देवता, श्रीमद्वाग्भवकूटेति बीजं, मध्यकूटेति शक्तिः, शक्तिकूटेति कीलकं, श्री ललिता महात्रिपुर सुंदरी प्रसाद सिद्धि द्वारा चिंतित फलावाप्त्यर्थे जपे विनियोगः। अथ ध्यानम्। सिन्दूरारुणविग्रहान् त्रिनयनां माणिक्यमौलस्फुरत् तारानायकशेखरां स्मितमुखी मापीनवक्षोरुहाम् पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रति सौम्यां रत्नघटस्थरक्तचरणा ध्यायेत् परामम्बिका। अरुणा करुणातरङ्गिताक्षी धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृता मयूखैरहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षी हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकल सुरनुतां सर्वसम्पत्प्रदात्रीम् सकुङ्कुमविलेपनमलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां शशरचाप पाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्य भूषाम्बरा जपाकुसुमभासुराजिपविदौ जपविधौ स्मरेदम्बिकाम्। अथ श्री ललिता सहस्रनाम स्तोत्रम्। ॐ श्री माता श्री महाराजी श्रीमत् सिंहासनेश्वरी चिदग्निकुंड संभूता देव कार्य समुद्यता। उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुको दण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राज दलिकस्थलशोभिता मुखचन्द्रकलङ्काभ मृगनाभिविशेषका वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका वक्त्रलक्ष्मीपरिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभ नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा कदम्बमञ्जरी क्लृप्त कर्णपूरमनोहरा ताटङ्कयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षि दिगन्तरा निजसल्लापमाधुर्य विनिर्भर्त्सितकच्छपि मन्दस्मितप्रभापूरमज्जत्कामेश मानसा अनाकलितसादृश्य चिबुकश्रीविराजिता कामेश बद्धमाङ्गल्य सूत्रशोभितकन्धरा कनकाङ्गद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिन्ताकलोलमुक्ताफलान्विता कामेश्वर प्रेम रत्न मणिप्रतिपणस्तनी नाभ्यालवालरोमाली लता फलकुचद्वयी लक्षरोमलताधार तासमुन्नेय मध्यमा स्तनभारदन्मध्यबन्धमलतया तरुणारुणकौसुम्भ वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिका रम्य रशनादामभूषिता कामेश ज्ञात सौभाग्य मार्दवोरुद्वयान्विता माणिक्यमुकुटाकार जानुद्वय विराजिता इन्द्रगोपपरिक्षिप्त स्मरतूणाभजङ्गिका गूढगुल्फा कूर्मपृष्ठ जयिष्णुप्रपदान्विता नखदीधीति सञ्छन्न नमज्जनतपो तमो गुणा पदद्वय प्रभा जाल पराकृत सरोरुहा सिञ्जानमणिमञ्जीरमण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्य शेवधीः सर्वारुणनवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्मटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षि गणसङ्घात स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्दूरव्रज सेविता अश्वारूढाधिष्ठिताश्व कोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुध परिष्कृता गेय चक्ररथारूढ मन्त्रिणी परिसेविता किरिचक्ररथारूढ दण्डनाथ पुरस्कृता ज्वालामालिनिका क्षिप्त वहने प्राकार मध्यगा भण्डसैन्यवधोद्युक्त शक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षण समुत्सुका भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विशङ्ग वदतोषिता विशुक्र प्राणहरण वाराहि वीर्यनन्दिता कामेश्वर मुखालोक कल्पित श्रीगणेश्वरा महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त वर्षिणी। कराङ्गुलीनखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा हरनेत्राग्निसन्दग्ध कामसञ्जीवनौषधीः श्रीमद्वाग्भवकूटैक स्वरूप मुखपङ्कजा कंठादः कटिपर्यन्त मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्न कट्यधो भागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकलेवरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलांगना कुलांतस्था कौलिनी कुलयोगिनी अकुला समयांतस्था समयाचार तत्परा मूलाधार धारैक निलया ब्रह्मग्रंथि विभेदिनी मणिपूरांतरुदिता विष्णुग्रंथ विभेदिनी आज्ञाचक्रांतरालस्था रुद्रग्रंथि विभेदिनी सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी तड्डलता समरुचि षट्चक्रोपरि संस्थिता महाशक्ति कुंडलिनी विसतन्तुतनीयसी भवानी भावना गम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी भक्तप्रिया भक्तिगम्या भक्तिवश्य भयापहा शांभवी शारदाराध्या शर्वाणी शर्मदायिनी शांकरी श्रीकरी साध्वी शरच्चंद्र निभानना शातोदरी शांतमती न्याधारा निरंजना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शांता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपंचा निराश्रया नित्य शुद्धा नित्य बुद्धा निरवद्या निरंतरा निष्कारणा निष्कलंका निरुपाधिर्निरीश्वरा नीरागा रागमथनी निर्मदा मदनाशिनी निश्चिंता निरहंकारा निर्मोहा मोहनाशिनी निर्ममा ममता हंत्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहरी सुखप्रदा दशदूरा दुराचार शमनी दोषवर्जिता सर्वज्ञा सान्द्र करुणा समानाधिक वर्जिता सर्वशक्तिमयी सर्वमंगला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमंत्रस्वरूपिणी सर्वयंत्रात्मिका सर्वतंत्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोग महैश्वर्य महावीर्य महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महातंत्र महामंत्र महायंत्र महासना महायागक्रमाराध्या महाभैरव पूजिता महेश्वर महाकल्प महातांडव साक्षिणी महाकामेश महिषी महात्रिपुर सुंदरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टि कलामयी महाचतुष्षष्टि कोटि योगिनी गणसेविता मनुविद्या चंद्रविद्या चंद्रमंडल मध्यगा चारुरूपा चारुहासा चारुचंद्र कलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मराग समप्रभा पंचप्रेतासनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञान घन रूपिणी ध्यान ध्यातृध्येय रूपा धर्माधर्म विवर्जिता विश्वरूपा जागरिणी स्वपंती तैजसात्मिका। सुप्ता प्राज्यात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविंद रूपिणी संहारिणी रुद्ररूपा तिरोधान करीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायणा भानुमंडल मध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्र शीर्ष वदना सहस्राक्षी सहस्रपात आप कीट जननी वर्णाश्रम विधायिनी निजाज्या रूप निगमा पुण्या पुण्य फलप्रदा श्रुती सीमंत सिंदूरी कृतपादाब्ज धूलिका सकलागम संदोह शुक्ति संपुट मौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अंबिका नादि निधना हरे ब्रह्मेंद्र सेविता नारायणी नादरूपा नामरूप विवर्जिता ह्रींकारी ह्रीमती हृद्या हेयोपादेय वर्जिता काम्या कामकला रूपा कदम्ब कुसुम प्रिया कल्याणी जगती कंदा करुणा रस सागरा कलावती कलालापा कांता कादंबरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेद वेद्या विंध्याचल निवासिनी विधात्री वेद जननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रजपालिनी क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता विजया विमला वन्द्या वन्दारु जनवत्सला वाग्वादिनी वामकेशी वहनि मण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषण्डा सदाचार प्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादन चंद्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्माद्यानन्द सन्ततिः परा प्रत्यचिती रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानस हंसिका कामेश्वर प्राणनाडी कृतिज्या कामपूजिता शृंगार रस संपूर्णा जया जालंधर स्थिता ओड्याणपीठ निलया बिंदुमंडलवासिनी रहोयाग क्रमाराध्या रहस्तर्पण तर्पिता सद्यः प्रसादिनी विश्व साक्षिणी साक्षिवर्जिता षडंग देवता युक्ता षाड्गुण्य परिपूरिता नित्यक्लिन्ना निरुपमा निर्वाण सुखदायिनी नित्या षोडशिका रूपा श्रीकंठार्ध शरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूल प्रकृतिरव्यक्ता व्यक्ता व्यक्त स्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्ति शिवङ्करी तत्वासना तत्त्वमयी पंचकोशांतरस्थिता निसीम महिमा नित्य यौवना पदशालिनी पदपूरित रक्ताक्षी पाटल गण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रुशोभना सुरनायिका पाकठी कांतिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धि चक्र निलया रक्तवर्णा त्रिलोचना खट्वाङ्गाद्य प्रहरणा वदनैक समन्विता पायसान्न प्रिया त्वक्स्था पशुलोक भयंकरी अमृतादि महाशक्ति संवृता डाकिनीश्वरी अनाहताब्ज निलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिर संस्थिता कालरात्र्यादिशक्त्यौघ वृता स्निग्धौ धनप्रिया महावीरेन्द्र वरदा राकिण्यम्बा स्वरूपिणी मणिपूराब्ज निलया वदनत्रय संयुता वज्रादिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडानप्रीतमानसा समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्र मनोहरा शूलाद्यायुध संपन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्धिन्यादि समन्विता दध्यन्नासक्त हृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पंचवक्त्रास्थि संस्थिता अंकुशादि प्रहरणा वरदादि निषेविता मुद्गौदनासक्त चित्ता साकिन्यम्बा स्वरूपिणी आज्या चक्राब्ज निलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्य शक्ति समन्विता हरिद्रानैकरसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ल संस्थिता सर्वतोमुखी सर्वौदन प्रीत चित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मे श्रुस्मृतिरनुतमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवण कीर्तना पुलोमजार्चिता बंध मोचनी बंधुरालका विमर्श रूपिणी विद्या वियदादि जगत प्रसूः सर्वव्याधि प्रशमनी सर्व मृत्यु निवारिणी अग्रगण्या चिन्त्य रूपा कलिकल्मषनाशिनी कात्यायनी कालहंत्री कमलाक्ष निषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्यन्त्री निखिलेश्वरी मैत्र्यादि वासना लभ्या महाप्रलय साक्षिणी पराशक्ति परानिष्ठा प्रज्ञान घनरूपिणी माध्वी मत्ता मातृका वर्णरूपिणी महाकैलास निलया मृणाल मृदुदोर्लता महनीया दया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्री षोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्ष किंकरी भूत कमला कोटि सेविता शिरस्थिता चंद्रनिभा भालस्थेन्द्र धनुः प्रभा हृदयस्था रविप्रख्या त्रिकोणांतर दीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञ विनाशिनी दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर् गोमाता गुह जन्म भूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्त तिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालाप विनोदिनी सचामर रमा वाणी सव्य दक्षिण सेविता आदिशक्ति रमेयात्मा परमा पावना कृतिः अनेक कोटि ब्रह्मांड जननी दिव्य विग्रहा क्लींकारी केवला गुह्या कैवल्य पददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्ति त्रिदशेश्वरी त्र्यक्षरी दिव्य गंधाढ्या सिंदूर तिलकांचिता उमा शैलेंद्र तनया गौरी गंधर्व सेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञान विग्रहा सर्व वेदांत संवेद्या सत्यानंद स्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्त ब्रह्मांड मंडला अदृश्य दृश्य रहिता विज्ञात्री वेद्य वर्जिता। योगिनी योगदा योग्या योगानंदा युगंधरा, इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी, सर्वाधारा सुप्रतिष्ठा सदसद्रूप धारिणी, अष्टमूर्ति रजा जैत्री लोकयात्रा विधायिनी, एकाकिनी भूमरूपा निर्द्वैता द्वैत वर्जिता, अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्य स्वरूपिणी, बृहती ब्राह्मणी ब्राह्मी ब्रह्मानंदा बलप्रिया, भाषा रूपा बृहत्सेना भावा भाव विवर्जिता, सुखाराध्या शुभकरी शोभना सुलभा गतिः, राजराजेश्वरी राज्यदायिनी राजवल्लभा, राजकृपा राजपीठ निवेशित निजाश्रिता, राज्यलक्ष्मी कोशनाथा चतुरंग बलेश्वरी, साम्राज्यदायिनी सत्यसंधा सागर मेखला, दीक्षिता दैत्य शमनी सर्वलोकवशंकरी, सर्वार्थदात्री सावित्री सचिदानंद रूपिणी, देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी, सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी, सर्वोपाधि विनिर्मुक्ता सदाशिव पतिव्रता, संप्रदायेश्वरी साध्वी गुरुमंडल रूपिणी, कुलोत्तीर्ण भगाराध्या माया मधुमती मही, गुणाम नहीं गणाम्बा गुह्यकाराध्या कोमलांगी गुरुप्रिया, स्वतंत्रा सर्वतंत्रेशी दक्षिणा मूर्तिरूपिणी, सनकादि समाराध्या शिवज्ञान प्रदायिनी, चित्कलानंद कलिका प्रेम रूपा प्रियंकरी, नाम पारायण प्रीता नंदी विद्या नटेश्वरी, मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी, लास्य प्रिया लयकरी लज्जारंभादि वंदिता, भवदा वसुधा वृष्टिः पापारण्यदवानला, दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा, भाग्याब्धि चंद्रिका भक्त चित्त केकी घना घना, रोग पर्वत दम्भोलिर्मृत्युदारु कुठारिका, महेश्वरी महाकाली महाग्रासा महाशना, अपर्णा चंडिका चंड मुंडा सुरनिषूदिनी, क्षराक्षरात्मिका सर्व लोकेशी विश्वधारिणी, त्रिवर्गदात्री सुभगा त्र्यंबका त्रिगुणात्मिका, स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः, ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता, दुराराध्या दुराधर्षा पाटली कुसुमप्रिया, महती मेरुनिलया मंदार कुसुमप्रिया, वीराराध्या विराड रूपा विरजा विश्वतोमुखी, प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी, मार्तंड भैरवाराध्या मंत्रिणी न्यस्तराजदूः, त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा, सत्यज्ञानानन्दरूपा सामरस्य परायणा, कपर्दिनी कलामाला कामदुःकामरूपिणी, कलानिधिः काव्यकला रसज्ञा रसशेवधीः, पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा, परञ्ज्योतिः परन्धाम परमाणुः परा परा, पाशहस्ता पाशहन्त्री परमन्त्र विभेदिनी, मूर्ता मूर्ता नित्यतृप्ता मुनिमानस हंसिका, सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती, ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता, प्रसवित्री प्रचण्डाज्या प्रतिष्ठा प्रकटाकृतिः, प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी, विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः, मुकुन्दा मुक्तिनिलया विमूलविग्रहरूपिणी, भावज्य भवरोघग्नि भवचक्रप्रवर्तिनी, छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी, उदार कीर्तिरुद्दाम वैभवा वर्णरूपिणी, जन्म मृत्यु जरा तप्त जन विश्रांति दायिनी, सर्वोपनिषदुद्घुष्टात् शान्त्यतीत। कलात्मिका गंभीरा गगनान्तस्था गर्विता गानलोलुपा कल्पना रहिता काष्ठा कांता कांतार्थ विग्रहा कार्य कारण निर्मुक्ता कामकेली तरंगिता कनक कनकता टंका लीला विग्रह धारिणी अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्र प्रसादिनी अंतर्मुख समाराध्य बहिर्मुख सुदुर्लभा त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुर मालिनी निरामया निरालंबा स्वात्मा रामा सुधा श्रुतिः संसार पंक निर्मग्न समुद्धरण पंडिता यज्ञ प्रिया यज्ञ कर्त्री यजमान स्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्य विवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनि निलया कूटस्था कुलरूपिणी वीरगोष्ठे प्रिया वीरा नैष्कर्म्या नादरूपिणी विज्ञान कलना कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगान प्रिया सौम्य सदाशिव कुटुंबिनी सव्याप सव्यग् मार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता चैतन्यार्घ्य समाराध्य चैतन्य कुसुम प्रिया सदोदिता सदा तुष्टा तरुणादित्य पाटला दक्षिणा दक्षिणाराध्य दरस्मेर मुखाम्बुजा कौलिनी केवलानर्घ्य कैवल्य पददायिनी स्तोत्र प्रिया स्तुतिमती श्रुति संस्तुत वैभवा मनस्विनी मानवती महेशी मंगलाकृतिः विश्वमाता जगद्धात्री विशालाक्षि विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशि विमानस्था वज्रिणी वामकेश्वरी पंचयज्ञ प्रिया पंचप्रेत मंचाधिशायिनी पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शंभुमोहिनी धराधर सुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका बंधुक कुसुम प्रख्या बाला लीला विनोदिनी सुमंगली सुखकरी सुवेशाढ्य सुवासिनी सुवासिनी अर्चना प्रीता शोभना शुद्ध मानसा विन्दुतर्पण संतुष्टा पूर्वजा त्रिपुरांबिका दशमुद्रा समाराध्या त्रिपुरा शिवशंकरी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेय स्वरूपिणी योनिमुद्रा त्रिखंडेशी त्रिगुणांबा त्रिकोणगा अनघा अनघाद्भुत चारित्र वांछितार्थ प्रदायिनी अभ्यासातिशय ज्ञाता षडध्वातीत रूपिणी अव्याज करुणा मूर्तिरज्ञानध्वान्त दीपिका आबाल गोप विदिता सर्वानुल्लंघ्य शासना श्री चक्रराज निलया श्रीमत्त्रिपुर सुंदरी श्री शिवा शिवशक्त्यैक्य रूपिणी ललितांबिका एवं श्री ललिता देव्या नाम्ना साहस्रकं जगुः। ओ इति श्री ब्रह्मांड पुराणे उत्तरखंडे श्री हयग्रीवागस्त्य संवादे श्री ललिता सहस्रनाम स्तोत्र कथनं संपन्नम्। ओम श्री मात्रे नमः। हे जगदम्बे, हे ललितांबिका, आपकी अनंत कृपा से आज का यह पारायण शांति पूर्वक संपन्न हुआ। यदि पाठ में कहीं त्रुटि हुई हो, उच्चारण में कमी रह गई हो या मन एकाग्र न हो पाया हो, तो हे माँ, उसे आप अपने अज्ञान बालकों की भूल समझकर क्षमा करें। आपकी कृपा से ही यह पाठ संभव हुआ है। और आपकी शक्ति से ही इसका फल हम तक समस्त और हम समस्त जगत विश्व तक पहुंचे। हे माँ, हमारे जीवन में सत्य, साहस, करुणा, प्रेम और स्थिरता बनी रहे। हम सदैव धर्म धर्म मार्ग पर चले और आपके चरणों में भक्ति अर्पित करें। आपका यह अनुग्रह हमारे घर परिवार और समाज में विश्व में शांति, समृद्धि और शक्ति का संचार करे। ओम तत्सत। ओम श्री मात्रे नमः। शक्ति संकल्प। मैं प्रेमयी भी हूँ और प्रचंड अग्नि भी। मुझे कोई रोक नहीं सकता। अन्याय के आगे झुकना मेरी नियति नहीं। मैं अत्याचार को चूर चूर कर दूंगी। मेरी आत्मा अजय है। मैं स्वयं काली और चंडी का रूप हूँ। मैं निर्भीक हूँ। मेरे शब्द और कर्म सिंहनाद है। जो सत्य है, धर्म है, उसकी रक्षा के लिए मैं आग बन कर खड़ी हूँ। मेरी करुणा में मेरी करुणा को कोई मेरी कमजोरी न समझे। मेरे भीतर असीम पराक्रम छिपा है। मैं अन्याय की नाशिनी और प्रेम की रक्षक शक्ति हूँ। मैं अपने अस्तित्व की रक्षा के लिए किसी के भी सामने पर्वत सी अटल खड़ी रहूंगी। मेरी वाणी वज्र, मेरा हृदय प्रेम और मेरी आत्मा शक्ति है। मैं हर परिस्थिति में स्थिर, समबुद्धि और शांत रहूंगी। अहंकार और ममता के बंधन मुझे कभी बांध नहीं सकते, हमें कभी बांध नहीं सकते, हमें कभी बांध नहीं सकते। ओम असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। ओम द्यौ शांतिरंतरिक्षं शांति, पृथिवी शांति राप शांतिरौषधय शांतिर्वनस्पतय शांतिर्विश्वे देवा शांतिर्ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। शक्तिनाथ, हम ही दुर्गा, हम ही काली, ना अन्याय सहेंगे ना करेंगे, सत्य की रक्षा करेंगे। हम निर्भय, हम अजय, हम शक्ति, हम ज्योति है, हम प्रेम है, हम पराक्रम है। अत्याचार का अंत करेंगे। हम चंडी, हम भद्रकाली, न झुकेंगे न डरेंगे। माँ की शक्ति हमारे भीतर है, माँ की शक्ति मेरे भीतर है, माँ की शक्ति मेरे भीतर है। भगवान जी की जय। 33 कोटि देवी देवताओं की जय। कुल देवी देवताओं की जय। इष्ट देवी देवताओं की जय। अपने अपने गुरुजनों की जय। अपने पितृगणों की जय। आज के आनंद की जय। धर्म की जय हो, धर्म की जय हो। अधर्म का नाश हो, अधर्म का नाश हो। विश्व का कल्याण हो, विश्व का कल्याण हो। गीता रामायण का पाठ हो, गीता रामायण का पाठ हो। बच्चों में संस्कार हो, बच्चों में संस्कार हो। मानव में सद्भावना हो, मानव में सद्भावना हो। गो हत्या बंद हो, गो हत्या बंद हो। पशु हत्या बंद हो, पशु हत्या बंद हो। जीव हत्या बंद हो, जीव हत्या बंद हो। ओम नमः पार्वती पतये, हर हर महादेव हर। चलिए, जय माता दी, जय ललिता अंबिका, जय कामाक्षी। बहुत सुंदर आनंद समय पर।